नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः डॉक्टर मारार्जी प्रधान वार्ताः वाहन्य एतस्मिन् वर्षस्य आरम्भे वाहन विपण्यां मारुति सुजुकी प्रथमस्थानम् अलङ्ककार। तेलुगु अभिनेतुः श्री नागार्जुन महोदयस्य वित्तमूल्ये अद्भुतावह पुरोगतिः। वार्ताः सविस्तरम्। 25-द्विसहस्रतमे एतस्मिन् वर्षारम्भे 2 लक्षात् परं वाहनानि विक्रीय विपण्यां मारुति सुजुकी प्रथमस्थानम् अलङ्ककार। अतीतवर्षे एतत्स्थानं टाटायाः पञ्च् इति नामवाहकस्य आसीत्। दक्षिणकोरिया वाहननिर्माणसङ्घस्य ह्युण्डाई इति नाम्नः क्रेटा श्रेणिः विपण्यां मेधावित्वं प्रकटयन्नेव वर्तते। तेलुगु अभिनेता नागार्जुन 500,000 कोटि रूप्यकाणि सम्पाद्य स्वस्य वित्तमूल्यं अमिताभ बच्चन, ऋतिक रोशन, सलमान खान प्रभृतीन् हिंदी अभिनेत्रान् अभिभूय पुरतः अगच्छत्। तथापि हिंदी अभिनेता शाहरुख खान, अभिनेत्री जूही चाव्ला च वित्तमूल्ये नागार्जुनस्य अग्रे एव वर्तेते। एका कौतुकवार्ता श्रूयताम्। तृश्शिवपेरूर मण्डलजाता जोसेफिन जोसेफ नाम युवती 14,000 किलोमीटर दूरम् एकाकिनी सती कार्याने 7 दिनेषु 19 भारतराज्यानि 3 केन्द्रभरणप्रदेशानि च सञ्चार्य प्रतिनिवृत्तवती। धन्यवादः।